अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। मद्यसेवनं विरुध्य युद्धम् इतोपि तीव्रीभूतं भवेत्। गृहमन्त्री अमितशाहः अद्य नार्को कोऑर्डिनेशन इत्येतस्य केन्द्रस्य 10मक्रमिकस्य उपवेशनस्य कुर्यात् अध्यक्षताम्। मद्यपदार्थेषु नियन्त्रणं कर्तुं मार्गदर्शिका प्रारूपमपि प्रकाशयेत् असौ। उत्तराखण्डस्य लिपुलेखमार्गेण भारत-चीन-सीमा-व्यापारः 6 वर्षाणाम् अनन्तरं पुनः भवेत् समारब्धः। 26 भारतीयव्यापारिणां प्रथमं दलं तिब्बतक्षेत्रे कुर्यात् प्रवेशम्। अयोध्यायां श्रीराममन्दिरे दानवञ्चनाप्रकरणे रामशङ्कर यादवं समेत्य त्रयः आरोपिणः निगडिताः। प्राथमिक्याम् आहत्य 8 जनानामस्ति नामोल्लेखः। प्रशासनेन औद्योगिक व्यावसायिकोपभोक्तृभ्यः सहायता उद्घोषिता। गृहेतरप्रयोगार्थम् उपयुज्यमानात् पैक्ड एलपीजी इत्येतस्मात् सर्वे प्रतिबन्धाः अपसारिताः। ओमानखात्याम् एकस्मिन् जलपोते जातस्य आक्रमणस्य अनन्तरं होर्मुज़ स्ट्रेट् इत्यत्र संघर्षः पुनः अभिवृद्धः। संयुक्तराष्ट्राभिकरणसमवायैः अवरोधितं निकषनाभियानम्। फीफा विश्वकप इत्येतस्यां प्रतियोगितायाम् इक्वाडोर दलेन प्रदर्शिता अद्भुता खेलभावना। जर्मनी इति दलं पराजित्य नॉकआउट इति चरणे प्राप्तं स्थानम्। प्रथमं तावत् नॉकआउट इति चरणं प्रविष्टवत् आइवरी कोस्ट इति दलं। तावत् निकोलस पेपे इत्येतेन कृतस्य गोलकद्वयस्य सहयोगपुरस्सरं कुरासाउ इत्येतत् दलं 0 विरुध्य अङ्कद्वयेन पराजितम्। प्रधानमंत्री नरेंद्र मोदी नवदिल्ल्यां गतदिने नीदरलैंड्स देशस्य महारानी इति पदासीनां मैक्सिमा इत्येतां सम्मिल्य प्रसन्नतां प्रकटितवान्। प्रधानमंत्री मोदी सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् नीदरलैंड्स देशस्य महारानी इति पदासीनां मैक्सिमाम् इत्येतां सम्मिल्य मोदम् अनुभवामि। महारानी मैक्सिमा इत्येषा संयुक्तराष्ट्रमहासचिवस्य वित्तीयस्वास्थ्याय विशिष्टाधिवक्तुः नियुक्त्यर्थम् अथ वित्तीय समावेशन प्रक्रियार्थं दीर्घकालतः वैश्विकस्तरे प्रकरणम् उत्थापयति। आवाभ्यां चर्चा कृता यत् कथं भारते आंकिकीय सार्वजनिकावसंरचना माध्यमेन समागता क्रान्तिः वित्तीयसेवाः अधिकं सुलभं करोति अथ ईज ऑफ लिविंग इति सुष्ठु जीवनपद्धतेः निर्माणाय उत्कृष्टं कार्यं समाचरति। भारतं जगतः सहयोगिदेशैः समं निजानुभवं संविभाजयितुं प्रतिबद्धमस्ति इति। भावाइयार इत्याख्या संस्कृतिः पश्चिमबङ्गालस्य कूचबिहारे जलपाईगुड़ी इत्यत्र अथ अलीपुरद्वारक्षेत्रेषु विशेषरूपेण लोकप्रिया अस्ति। एषा संस्कृतिः बंगाली राजवंशी लोकसंस्कृतेः अमूल्यरिक्थत्वेन मान्यते। एतस्मिन्नेव विषये लिखितं पुस्तकं संस्कृतिरत्नभाण्डार भावाइयार इतिहास इत्येतत् उपराष्ट्रपतिः CP राधाकृष्णन् वर्यः लोकार्पितवान्। एतस्मिन् अवसरे उपराष्ट्रपतिः कथितवान् यत् संस्कृतिरत्नभाण्डार भावाइयार इतिहास इति एतत् पुस्तकं सविशेषं प्रतिपादयति यत् सर्वे अपि वयं सम्मिल्य स्वीयां संस्कृतिम् उत्कर्षतां प्रापयामः। समारोहे राज्यसभायाः सांसदः हर्षवर्धन श्रृंगलाः, लोकसभायाः सांसदः जयन्तकुमार रॉयः अथ निखिलचन्द्र रॉयः विशिष्टातिथित्वेन उपस्थिताः आसन्। केन्द्र प्रशासनं मादकपदार्थविरोधे अभियानम् इतोपि द्रुतगत्या सञ्चालयति। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः अद्य नवदिल्ली स्थिते विज्ञानभवने नार्को कोऑर्डिनेशन सेंटर इत्येतस्य केन्द्रस्य 10मशीर्षस्तरीयोपवेशनस्य अध्यक्षतां कुर्यात्।
एतस्मिन् उपवेशने देशे मादकपदार्थानाम् अवैधरीत्या प्रयोगस्य अथ मद्यसेवनसमस्यानां निराकरणाय सामूहिकप्रयासानां समीक्षा करिष्यते। अथ आगामिवर्षत्रयस्य रणनीतिविषये विचारः तत्र भवेत्। एतस्मिन् उपवेशने 44 केन्द्रीयमन्त्रालयानां विभागानां च प्रतिनिधिभिः समं राज्यानां मादकपदार्थविधिप्रवर्तनाभिकरणानाम् 8,100 प्रतिनिधयः सम्मिलिताः भवेयुः इति। उत्तराखंड राज्यस्य पिथौरागढ़ जनपदे स्थितात् लिपुलेखमार्गतः भारत-चीन देशयोः मध्ये सीमव्यापारः 6 वर्षानन्तरं पुनः प्रारभते। एतदनु 26 भारतीयव्यापारिणां प्रथमः समूहः तिब्बतक्षेत्रं प्राप्स्यति। एतस्मिन् समूहे 17 व्यापारिणः अथ 9 सहायकाः सम्मिलिताः सन्ति। व्यापारं सुगमं निर्मातुं गुंजी इत्यत्र सीमशुल्ककार्यालयः उद्घाटितः अस्ति। प्रशासनेन साम्प्रतं यावत् 3,100 अपि अधिकव्यापारिणाम् आवेदनानि प्राप्तानि सन्ति। तावत् शीघ्रमेव 25 व्यापारिणां द्वितीयदलाय अपि गमनानुमतिपत्राणि प्रदास्यन्ते। 6 वर्षाणाम् अनन्तरं प्रारब्धेन व्यापारेण सीमवर्तिक्षेत्राणाम् अर्थव्यवस्था इतोपि नवगतिं प्राप्स्यति इति आशास्यते। अयोध्यायां श्रीरामजन्मभूमिमन्दिरे श्रद्धालुभिः अर्पितेन दानेन सह वित्तीया व्यवस्था भ्रष्टाचारविषयश्च गभीरविधिरूपं प्राप्नोत्। उत्तरप्रदेशप्रशासनस्य निर्देशे संघटितस्य विशेषान्वीक्षणदलस्य प्रारम्भिकप्रतिवेदनान्तर्गतम् अयोध्यारक्षिबलेन प्रकरणेन सम्बद्धा प्रथमा प्राथमिकी पञ्जीकृतास्ति। एषा प्राथमिकी श्रीरामजन्मभूमितीर्थक्षेत्रन्यासस्य सदस्यस्य कृष्णमोहनस्य प्रतिवेदनापुरस्सरं पञ्जीकृतास्ति। अवधेयं यत् एतस्मिन् प्रकरणे आरक्षिबलेन रामशंकर यादव टिन्नू समेताः 3 आरोपिणः निगडिताः सन्ति। तावत् आरक्षिबलेन 8 जनान् विरुध्य भ्रष्टाचारापराधिकषड्यन्त्रसम्बद्धासु धारासु प्रकरणानि पञ्जीकृतानि सन्ति इति। पश्चिमैशिया क्षेत्रे संकटस्थितौ एलपीजी इति वातेन्धनपूर्तौ परिष्करणानन्तरं केन्द्रप्रशासनेन औद्योगिक-व्यावसायिकोपभोक्तृभ्यः विशेषसहायता समुद्घोषिता अस्ति। प्रशासनेन गृहेतरप्रयुज्यमानायां वातेन्धनापूर्तौ सर्वे क्षेत्रीयप्रतिबन्धाः अपसारिताः सन्ति। आपूर्तिसङ्कटं प्रथमस्तरे एतावता निराकृतमस्ति। एतेन सहैव संकटावधौ सर्वथा निलम्बिता मात्राधिका वातेन्धनापूर्तिः अपि आंशिकरूपेण समुद्घाटिता अस्ति। सम्प्रति औद्योगिक-व्यावसायिकोपभोक्तृभ्यः संकटात् पूर्वं प्रयोगस्य प्रतिशतं 50% यावत् बल्क इति अधिकमात्रायां वातेन्धनापूर्तिः उपलब्धा भविष्यति। पेट्रोलियम प्राकृतिक गैस इति मन्त्रालयस्य अनुसारं एलपीजी इति वातेन्धनोत्पादने अथ आयातितस्य भण्डारस्य उपलब्धतायां परिष्कृतिमवलोक्य एव एषः निर्णयः स्वीकृतं गतः। प्रशासनेन स्पष्टीकृतं यत् गृहेषु उपभोगकर्तृभ्यः एलपीजी इति वातेन्धनस्य उपलब्धता प्रभाविता नैव भवेत्। अथ स्वच्छेन्धनरूपेण पीएनजी इत्यस्य विस्तारार्थमपि प्रयासाः सततं भविष्यन्ति एव इति। केन्द्रीय वाणिज्योद्योग मंत्री पीयूष गोयलः भारत ब्रिटेन मुक्त व्यापार संधिं भारतस्य सर्वाधिक व्यापक व्यापार संधित्वेन प्रतिपादितवान्। लंडन नगरे इंडिया ग्लोबल फोरम इत्येतस्य मञ्चस्य यूके इंडिया वीक इत्याख्यं कार्यक्रमम् असौ सम्बोधितवान्। पीयूष गोयलः तत्र कथितवान् यदि द्वयोः देशयोः उद्योगः एतस्य सन्धेः लाभं प्राप्नुयात् तर्हि आर्थिकसहभागितायाः सम्भावनाः असीमिताः सन्ति इति। The years are passing. This partnership with UK is taking many more dimensions. So now we have a very highly strategic partnership, whether it comes to technology, whether it's on investments, whether it's on defense and critical minerals. So we are growing our partnership with several dimensions.
राज्यसभायाः नवनिर्वाचिताः अथ पुनर्निर्वाचिताः सदस्याः गतदिने सदनस्य सदस्यरूपेण शपथं स्वीकृतवन्तः। राज्यसभायाः सभापतिः सीपी राधाकृष्णन्वर्यः संसद्भवने स्थिते राज्यसभाकक्षे 10 सदस्येभ्यः पदगोपनीयतायै प्रतिज्ञापितवान्। शपथं गृहीतवत्सु सदस्येषु आन्ध्रप्रदेश, झारखण्ड, तमिलनाडु, गुजरात, अरुणाचलप्रदेशोडिशा राज्यानां सदस्याः आसन्। एतस्मिन् अवसरे विधिन्यायराज्यमन्त्री अर्जुन राम मेघवालः, राज्यसभायाः महासचिवः पीसी मोदी, सदनस्य अनेके सदस्याः अथ अन्ये अपि गणमान्याः जनाः तत्र उपस्थिताः आसन्। बुधवासरे कोलकातानगरस्य तारातला इत्यत्र भवनध्वंसपरेण घटनाक्रमेण समग्रं पश्चिमबङ्गालराज्यं सन्त्रस्तमस्ति। एतस्याः दुर्घटनायाः अनन्तरं पश्चिमबङ्गालप्रशासनेन उच्चस्तरीयान्वीक्षणसमितेः सङ्घटनं कृतम्। अतिरिक्तमुख्यसचिवः राजेशपाण्डेः अस्याः समित्याः अध्यक्षं निर्वक्ष्यति। तेन सह आरक्षिप्रशासन, नगरनिगम इत्येतेषां शीर्षाधिकारिणः अथ IIT खड़गपुर इत्याख्यायाः संस्थायाः विशेषज्ञाः अपि सम्मिलिताः सन्ति। प्रशासनेन समित्यै स्पष्टनिर्देशाः प्रदत्ताः यत् अन्वीक्षणं केवलं घटनायाः कारणाभिज्ञानं यावत् सीमितं न भवेत्, अपि तु भविष्ये एतादृशी दुर्घटना यथा न भवेत् तथा किञ्चन थर्ड पार्टी ऑडिट इति तन्त्रमपि समित्या करणीयम्। एषा समितिः 7 दिवसाभ्यन्तरे स्वीयं वृत्तं प्रशासनसमक्षम् उपस्थापयिष्यति इति। ऐषमः पद्मपुरस्कारैः सम्मानिताः परिजनसहकृताः गणमान्याः नवदिल्लीस्थितं राष्ट्रिययुद्धस्मारकम् उपेत्य देशाय सर्वोच्चबलिदानं कृतवद्भ्यः वीरसैनिकेभ्यः श्रद्धाञ्जलिं समर्पितवन्तः। ततः परं पद्मपुरस्कारविजेतारः राष्ट्रपतिभवनस्य भ्रमणं कृत्वा एतस्य ऐतिहासिकस्थापत्यविशेषताः ज्ञातवन्तः। ततः परं गणमान्याः प्रधानमन्त्रीसङ्ग्रहालयं गत्वा भारतस्य प्रधानमन्त्रिणां जीवनेन, योगदानेन अथ देशाय कृतेन विकासेन सम्बद्धां प्रदर्शनीम् अवलोकितवन्तः। एषा यात्रा देशभक्ति, राष्ट्रीय गौरव, लोकतान्त्रिकमूल्यानि प्रति सम्मानभावनां सुदृढां कृतवती इति। हॉर्मुज़ स्ट्रेट वैश्विक सामुद्रिक व्यापारोर्जापूर्तिमभिलक्ष्य चिन्ताः समुत्पन्नाः। तत्र ओमानखात्याम् एकस्मिन् जलपोते जातस्य आक्रमणस्य अनन्तरं हॉर्मुज़ स्ट्रेट इत्यत्र संघर्षः पुनः अभिवृद्धः। तावत् उक्तसूचनां प्राप्य संयुक्तराष्ट्राभिकरणस्य समवायैः तत्र मार्गतः निकसनाभियानम् अवरोधितम् इति। फीफा विश्वकप इत्येतस्यां प्रतियोगितायाम् इक्वाडोर दलेन प्रदर्शितं बृहत्स्तरे परिवर्तनं। जर्मनी इति दलं पराजित्य नॉकआउट इति चरणे प्राप्तं स्थानम्। प्रथमं तावत् नॉकआउट इति चरणं प्रविष्टवत् आइवरी कोस्ट इत्येतत् दलं। तावत् निकोलस पेपे इत्येतेन कृतस्य गोलकद्वयस्य सहयोगपुरस्सरं कुरासाओ इत्येतत् दलं 0 विरुध्य अङ्कद्वयेन पराजितम् इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।